लक्ष्मीमीशानां सूर्याभां त्र्यमेश्वरीं चन्द्रसूर्याग्नि सर्वाभां श्रीमहालक्ष्मीर्भवास्महे शतमानं भवति शतायुः पुरुषश्चतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते मानस्य परमेश्वरस्य यजमानस्य राजकीय उन्नत पदवीयोग्यता प्रसिद्धिरस्तु तथास्तु राजद्वारे राजमुखे सर्वदा दिग्विजयोस्तु तथास्तु सकल मनोभीष्ट सिद्धिरस्तु शतमानं भवति शतायुः सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सदा शिवो यो वेदासुरप्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः। सांगत परिवार समेत श्री उमामहेश्वर स्वामी नमः भद्रकाली सहित वीरभद्र स्वामी नमः तव पादरविन्द्योः वेदो प्रसुभरविन्दो स्मरामि। ओम अघोर मेनो विश्वप्तेन मित्रावरुणात् छेदे हिरण्यरूपस्य हिरण्यहृदृङ्गमानवाच्येद हिरण्यवर्णाः हिरण्ययाः पर्योने निषद्ध्या हिरण्ययो धाददत्यन्नावश्यै नमो नमो भूतजानमानोनाकेतुषुतामेत्यग्रे भागदेवेभ्यो विददात्यायस्मचन्द्रमास्त्रदेभ्यमायोः अभिवस्त्रा सुषण्यन्यर्षाविधिनो सुतपाः पूयमानः